तदक्लिवे स्वकर्मणः सर्देवे कोनो ददत्त सद्गुण्याते द्रवदक्षिणां समर्पयामि योक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षं जीव ओंकाराय नमो नमः यस्य न विद्यते नमन्ति देवता सर्वानकारं तं नमाम्यहं महादेवं महावक्त्रं महाध्यानपरायणं महापापहरं देवमकारं तं नमाम्यहं शिवात्परतरो नासि शिवदासे सुरेशया समन्ति सर्वपापैः सकारं तं नमाम्यहं वाहनं वृषभो यस्य वासुकी खण्डभूषणं वामे शक्तिधं देवमकारं तं नमाम्यहं यत्र यत्र स्थितो देवा सर्वव्यापी महेश्वरा योगुलं सर्वदेवानां यकारं तं नमाम्यहं इदं सदक्षरस्तोत्रं प्रातरुद्धाय पठे मुच्यते सर्वपापेभ्यो शिवलोकं स गच्छति साङ्गाभ्यां सवरिमाणाभ्यां सायुधाभ्यां ससतिकाभ्यां सवाहनाभ्यां श्रीभवानी शङ्कराभ्यां नमः।